नमो नमः श्रीमात्रे नमः। ओम खं ब्रह्म। अद्य वयं विशाखादत्तस्य अभिसारिका वञ्चितकम् इत्याख्यस्य नाटकस्य अष्टाविंशतिभागस्य विषये आलोचनां कुर्मः। तर्हि अयान्तु विषयारम्भं करिष्यामः। अभिसारिका वञ्चितकम् ईदृशं काव्यं भवति दृश्यकाव्यम्। अभिसारिका वञ्चितकम् इत्यस्य अन्यनाम किम्? अभिसारिका वञ्चितकम् अथवा अभिसारिका वञ्चिकम्। अभिसारिका वञ्चितकम् केनाख्यानपरकं भवति? ऐतिहासिक प्रेमाख्यानपरकं भवति। अभिसारिका वञ्चितकम् इत्यस्मिन् रूपके केषां चरित्रं चित्रितमस्ति? वत्सराज उदयन वासवदत्ता पद्मावतीनाम्। अभिसारिका वञ्चितं रूपकं केन स्मृतं? भोजदेवेन सरस्वती कंठाभरण ग्रंथे। अभिसारिका वञ्चितकम् इति रूपकं सम्प्रत्युपलभ्यते उत अनुपलभ्यते? अनुपलभ्यते। अद्य एतावत्पर्यन्तम् अष्टाविंशतिभागस्य विषये वयम् आलोचनां कृतवन्तः। श्वः 29 भागस्य विषये आलोचनां करिष्यामः। अतः सर्वेभ्यः धन्यवादाः। नमो नमः।